प्रार्थये। अपि च मुख्यातिथित्वेन समागताः सन्ति डॉक्टर राजाराम शुक्ला महोदयाः, तानपि प्रार्थये कृपया वेदिकाम् अलङ्कुर्वन्तु इति। अपि च शिवराम अग्निहोत्री महाभागाः अत्र उपस्थिताः सन्ति, तानपि प्रार्थये कृपया वेदिकाम् अलङ्कुर्वन्तु इति। कृपया सर्वे अग्रे आगच्छन्तु इति प्रार्थयामि। जगति विद्यमानस्य सर्वस्यापि वस्तुनः शुद्धिर्भवति जलेन, तस्यापि जलस्य शुद्धिः कर्तव्या चेत् वेदमन्त्रः शरणीकरणीयः। इदानीं कार्यक्रमस्य विघ्नविघातपूर्वकसमाप्तये वैदिकं मङ्गलम् आचरति श्रीकरमहोदयः। श्रीगुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयामदेवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। ओम शांति शांति शांतिः। आगतं स्वागतं कुर्यादिति वर्तते उक्तिः। अतः आगतान् सर्वान् आगताश्च सर्वाः स्वागतीकुर्वन्ति अस्माकं विश्वविद्यालयस्य मान्याः कुलसचिवाः प्रोफेसर MK श्रीधरमहोदयाः। नमस्सभाभ्यः सभापतिभ्यश्च। कर्नाटक संस्कृत विश्वविद्यालयस्य परतः वेदिकायाम् उपस्थितानां सर्वेषां गण्यानां कृते अहं हार्दं स्वागतं व्याहरामि। इदानीं संस्कृतरूपकोत्सवस्य उद्घाटनसमारम्भः भवति। अस्मिन् सन्दर्भे उद्घाटनं कर्तुं मान्याः प्रोफेसर राजाराम शुक्लवर्यः काशी हिंदू विश्वविद्यालयतः वाराणसीतः विशेषेण आगतवन्तः सन्ति। तेषां कृते संस्कृत विश्वविद्यालयस्य परतः हार्दं स्वागतं व्याहरामि। अद्य शिक्षकदिनमपि अस्मिन् देशे सर्वत्रेषु मण्डलेषु राज्येषु इदानीं शिक्षकदिनम् आचर्यते। अतः चामराजेन्द्र संस्कृत महाविद्यालयस्य भूतपूर्व उपन्यासकाः प्राध्यापकाः मान्याः वेद विद्वांसः श्री शिवराम अग्निहोत्रिणः अपि आगतवन्तः सन्ति। तेषां कृते सम्मानम् अपि भविष्यति। अस्मिन् सन्दर्भे शिक्षकदिनोत्सवम् आचरितुं तत्सन्दर्भे तेषां कृते अपि अहं स्वागतं व्याहरामि। कर्नाटक संस्कृत विश्वविद्यालयस्य प्रभारकुलपतयः मान्याः डॉक्टर श्रीनिवास वर्केडी महोदयाः अपि सन्ति। तेषां कृते अपि अहं स्वागतं व्याहरामि। इदानीं संस्कृत रूपकोत्सवस्य समये निर्णेतुं मान्याः निर्णायकाः समागताः सन्ति। विशेषेण अस्मद् प्रशिक्षणसमितेः निकटपूर्वा सदस्याः, कर्नाटक सर्वकारस्य विधानपरिषत् सदस्याः, संस्कृत प्राध्यापकाः, NMKRV कॉलेज संस्कृत विभागाध्यक्षाः, मान्याः डॉक्टर SR लीलावर्या अपि आगतवत्यः सन्ति। तासां कृते अपि अहं हार्दिक
स्वागतान् व्याहरामि। तथा रीत्या डॉक्टर विद्वान् नरहरिभट्ट वर्यः तथापि शिवराजप्प महोदयाः अपि आगतवतः सन्ति। तेषां कृते अपि हार्दं स्वागतं व्याहरामि। अस्मिन् दिने संस्कृतरूपकोत्सवे आहत्य 14 नाटकानि भविष्यन्ति। भासस्य नाटकं तथापि आधुनिकनाटकमपि अत्र प्रदर्श्यते। विशेषेण बहवः महाविद्यालयाः तथापि तत्र विद्यालयानां प्राचार्याः, नाटकगणाः, सदस्याः, अन्ये अध्यापकाः सर्वेपि अत्र आगतवन्तः सन्ति। तेषां कृते अहं हार्दं स्वागतं व्याहरामि। संस्कृतविश्वविद्यालयस्य अन्ये अधिकारिणः सन्ति। विशेषेण अध्ययनाङ्गस्य तथापि भाषाशास्त्र निकायानाम् अध्यक्षाः प्रोफेसर् वीरनारायण पाण्डुरङ्गी महोदयाः, गिरीशचन्द्र महोदयाः, अन्ये अध्यापकाः सर्वेपि अत्र बोधकेतरवर्गस्य सदस्याः अपि सन्ति। तेषां कृते अहं हार्दं स्वागतं व्याहरामि। अस्मद् आह्वानम् अङ्गीकृत्य समूहमाध्यमप्रतिनिधयः अपि अत्र सन्ति। तेषां कृते अपि स्वागतं व्याहरामि। इदानीम् उद्घाटनं भविष्यति दीपज्योतिज्वालनद्वारा। स्वागतं कृतवद्भ्यः मान्येभ्यः कुलसचिवेभ्यः अपि स्वागतं व्याहरामि। इदानीं दीपप्रज्वालनपूर्वकं कार्यक्रमस्य उद्घाटनं भवति। अतः प्रार्थये वेदिकायाम् उपस्थितान् सर्वान्। उद्घाटनं कृतवद्भ्यः सर्वेभ्यः धन्यवादाः समर्प्यन्ते। अत्र कार्यक्रमस्य सारस्वतातिथिरूपेण समागताः सन्ति मान्याः विद्वांसः प्रोफेसर् राजारामशुक्ला महोदयाः। अत्र राजाराम इति शब्दः वर्तते। अयं रामः शास्त्रसाम्राज्यस्य राजा वर्तते। वाराणसीतः अत्र ते समागताः सन्ति। अतः तान् प्रार्थयामि स्ववचोभिः अस्मान् अनुगृह्णन्तु, अपि च छात्रानपि प्रेरयन्तु इति। शरदिन्दुविकास्यमन्दहासां स्फुरदिन्दीवरलोचनाभिरामाम् अरविन्दसमानसुन्दरास्याम् अरविन्दासनसुन्दरीमुपासे। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमसम्मान्याः अधिमञ्चं विराजमानाः वेदशास्त्रमूर्तयः अग्निहोत्रिमहाभागाः, अस्य विश्वविद्यालयस्य कुलपतयः
विद्वांसः अस्माकं सुहृदः आचार्यवरकेडिमहाभागाः, अस्य विश्वविद्यालयस्य विद्वांसः कुलसचिवाः, अस्माकं सम्मुखं विराजमानाः सर्वेपि विद्वांसः विदुष्यश्च। अयमस्ति रमणीयः अवसरः न केवलं विश्वविद्यालयस्य कृते, प्रत्युत समग्रस्य समाजस्य कृते, यद्वयम् एकमपि वा दिवसं शिक्षकदिवसत्वेन सम्मानयामः, तस्मिंश्च अवसरे कञ्चन शिक्षकविशेषं सम्मान्य अस्माकम् आदरभावं प्रकटयामः। शिक्षकः कदा सम्मानितो भवति? वयं तु उत्तरीयादि अर्पणेन माल्याद्यर्पणेन सम्माननं कृत्वा आत्मनः कृतकृत्यताम् अनुभवामः। परन्तु सम्मानितः शिक्षकः स्वस्य सम्माननं तदा मनुते यदः सः स्वसदृशान् शिष्यान् उत्पादयति, शिष्याश्च तत्सदृशान् शिष्यान् उत्पादयन्ति। सेयम् ईशोरिव दीर्घतरा परम्परा यदा शिष्यप्रशिष्याणां प्रचलति, वैदुष्यञ्च एकस्माद् विदुषः अन्यं विदुषं विद्वांसं सङ्क्रामते, तदा एव कस्यचन अध्यापकस्य वास्तविकं सम्माननं भवति। तत्र कस्यचन विदुषः अध्यापकस्य औपम्यं केन दातव्यं, गुरोः औपम्यं केन दातव्यम् इति विचार्यमाणे उपमेयः कश्चन उपमानविशेषः कश्चन न प्राप्तः। तत्र स्पर्शमणिः कश्चन पारस्मणिः इति भाषायाम् उच्यते, तस्य कश्चन विशेषः भवति। तस्य लौहेन स्पर्शे जाते तद् लौहं स्वर्णं भवति। तद्वदेव गुरोः सन्निकर्षे यः कश्चन अविद्वान् अपि मूढोऽपि जनः आगच्छति, सः तत्सदृशो भवति इति पारसमणि स्पर्शमणिः कश्चन उपमानतया दातुं शक्यते। परन्तु तस्यापि उपमानं न युज्यते इति भगवत्पादाः शङ्कराचार्याः वदन्ति। यत् तादृशस्पर्श गुरोः कश्चन विशेषः अस्ति, तस्य निकटे यः शिष्यः आगच्छति सः तं शिष्यं स्वसदृशं करोति, एवं तस्मिन् शिष्ये तत् सामर्थ्यमपि उत्पादयति यत् सः शिष्यः अन्यं स्वशिष्यम् अपि स्वसदृशं कुर्यात्। परन्तु स्पर्शमणेः तादृशं सामर्थ्यं न भवति। स्वसमीपम् आगतं लौहं तु स्वसदृशं करोति, परन्तु तल्लौहं स्वसमीपम् आगतं स्वर्णं कर्तुं न प्रभवति। दृष्टान्तो नैव दृष्टः त्रिभुवनझठरे सद्गुरोर्ज्ञानदातुः, स्पर्शश्चेत् तत्र कल्प्यः सनयति यदोः स्वर्णतामश्मसारं। सद्गुरोः कोऽपि दृष्टान्तः नास्ति। सद्गुरोः इति कथनेन किं कश्चन असद्गुरुः भवति इति वा? न। सद् नाम ब्रह्म, ब्रह्मणः यत् ज्ञानं, ब्रह्मज्ञानं यः ददाति, आत्मज्ञानं यः ददाति, तत्त्वज्ञानं यः ददाति, सः वस्तुतः गुरुः भवति। तस्य गुरोः समर्चया समाजः सत्कृतो भवति। अस्मिन् विश्वविद्यालये अद्य तादृशस्य गुरोः, तादृशस्य कश्चन एकस्य अध्यापकविशेषस्य सम्माननं क्रियते। तदर्थम् अयं सर्वोऽपि समाजः उपकृतो भवति। गुरोः समर्चनेन समाजः उपकृतो भवति। पूज्यपूजा व्यतिक्रमः दोषाय भवति। अतः अकरणे इदं प्रत्यवायजनकं भवति, करणेन लाभजनकं भवति। अतः एतादृशः यः प्रकल्पः भवद्भिः आदृतः सः अवश्यं स्तुत्यः। अस्मिन् अवसरे अहं
अत्र उपस्थितानाम् आचार्य अग्निमहोत्रोद्यानाम् अपि चरणेषु अस्मत्पक्षतः अपि प्रणततिथिः समर्पयामि। भवतश्च सर्वान् धन्यवादैः भूषयामि यदयम् उपक्रमः भवद्भिः कृतः। अस्मिंश्च क्रमे भवद्भिः रूपकोत्सवस्यापि आयोजनं कृतम्। अखिलराज्यस्तरे इयं स्पर्धा अयं कार्यक्रमः समायोजितः। तत्र च अयं जनः मुख्य अतिथित्वेन आहूतः। पश्यन्तु कियत् वैषम्यमत्र। अहं न्यायशास्त्रस्य अध्येता, तर्कशास्त्रस्य अध्येता, नाट्योत्सवे आहूतः। कियद्वैपरीत्यं भवति। एकं पद्यं स्मर्यते। कश्चन कविः कवितां सम्बोध्य वदति, संचरसाहितिवत्से श्रवसो रूपकण्ठमेव रसिकानां, नो चेत् आनखचूडं तार्किकभल्लूकमल्लदष्टास्याः। तार्किकभल्लूकाः मल्लाः ते भवन्ति, कवितां नाशयन्ति। तादृशः अत्र आहूतः। पश्यन्तु कियद्वैषम्यमस्ति। तार्किकाः कारणं विना कार्यस्य उत्पत्तिं न स्वीकुर्वन्ति। काव्यकारास्तु तदपि अलङ्कारत्वेन मन्वते। तत्र विभावना अलङ्कारः। यत्र कारणं विना कार्यजन्म भवति तत्र विभावना अलङ्कारः जायते। कारणं विना विभावना विनापि स्यात् कारणं कार्यजन्म चेत् पश्य लाक्षारसासिक्तं रक्तं तच्चरणद्वयम्। एवमेव तार्किकाः संदेहम् अयथार्थज्ञानं मन्वते, तस्मात् दोषजन्यमपि तद्भवति। तार्किकास्तु संदेहं काव्यकारास्तु संदेहम् अलङ्कारं मन्वते, तस्मात् गुणाय कल्पते संदेहः तेषां। तार्किकाः आहार्यबुद्धेः कारणत्वं प्रतिबन्धकत्वं वा न भवति इति मन्वते। काव्ये तु आहार्यबुद्धिरेव फलदायिनी भवति, फलप्रदा भवति। सर्वत्र आहार्यारोपः एव भवति इति कियद्वैषम्यमस्ति। तथापि एष जनः आहूतः इति भवतां कुलपतेः वैशिष्ट्यमिदम्। परन्तु बहवः तार्किकाः काव्यकाराः अपि अभूवन्। बहवः तथा उत्तमकोटिकाः कवयः तर्केषु कर्कशधियो वयमेव नान्ये, काव्येषु कोमलधियो वयमेव नान्ये इति बहवस्तादृशः अपि बभूवुः। यदा काव्यशास्त्रं निर्मितं, काव्यशास्त्रम् अन्यत् काव्यमन्यत्, शास्त्रनिर्माणं यदा जातं तदा तर्कस्य आवश्यकता अनुभूता। अतः उत्तरवर्तिनि काले बहवः तार्किकाः काव्यमार्गे प्रवृत्ताः अभूवन्। बहवश्च काव्यकाराः तर्कमार्गे प्रवृत्ताः अभूवन् इति परस्परम् अस्ति शास्त्राणां सर्वेषां मिथः संवादः। एकं शास्त्रम् अपरशास्त्रस्य विरोधि कदापि न भवति, सर्वदा पूरकमेव तिष्ठति। एकेन शास्त्रेण अपरं शास्त्रम् उपकृतमेव भवति, तदैव तस्य शास्त्रस्य पूर्णता भवति। अस्माभिः स्थूलदृष्ट्या दृश्यमाने इदम् अस्य विरोधि भवति, तत् तस्य विरोधि भवति इति ज्ञायते। लोके च तथा प्रवादः अस्ति, परन्तु तत्त्वतः दृश्यमाने एकं शास्त्रम् अन्यस्य शास्त्रस्य उपकार्येव भवति। काव्यमपि तथैव भवति। काव्येषु गतिः अत्यन्तं दुर्लभा भवति। तत्र भगवत्पादानां शङ्कराचार्याणां विषये श्रूयते यत्ते वेदेपि तथैव समानाधिकाराः, शास्त्रेपि तेषां तथैव समानाधिकाराः, काव्येपि तथैव समानाधिकाराः। प्रायशः वैदिकाः शास्त्रज्ञाः न भवन्ति, शास्त्रज्ञाः कवयो न भवन्ति।
एतत्त्रयं यस्य भवति तस्य महाभिमानः महागर्वो जायते, तस्य विनयः न भवति, क्षमा न भवति, कार्यकरणे चातुर्यं न भवति। केचन तादृशाः विरलाः भवन्ति येषु एतत् सर्वं भवति। पद्यं श्रावयामि, भगवत्पादानां विषये अस्ति। नानाम्नाय परिश्रमं कलयतां नास्त्येव शास्त्रेषु धीः। यैः आम्नायेषु वेदेषु परिश्रमः कृतः तेषां शास्त्रेषु गतिः प्रायशो न भवति। नानाम्नाय परिश्रमं कलयतां नास्त्येव शास्त्रेषु धीः। सत्योरप्यनयोर्द्वयोः न सुलभा साहिक्षितौ साहिती। काव्यकला तेषां सुलभा न भवति। अप्येतासु सतीषु त्रयमपि यस्य अस्ति, वेदे पाण्डित्यमस्ति, शास्त्रे पाण्डित्यमस्ति, काव्ये नैपुण्यमस्ति, अप्येतासु सतीषु नास्ति विनयः नाचार बुद्धिक्षमा चातुर्यः। आचारः नास्ति, यत्किमपि न्यूनं भवति, मिसिङ्ग् भवति। नाचार बुद्धिक्षमा चातुर्यः सच साच साच सच ताः आलम्ब्य खेलन्त्यमुम्। नानाम्नाय परिश्रमं कलयतां नास्त्येव शास्त्रेषु धीः। सत्योरप्यनयोर्द्वयोर्न सुलभा साहिक्षितौ साहिती। अप्येतासु सतीषु नास्ति विनयो नाचार बुद्धिक्षमा चातुर्यः। सच साच पूर्वमन्वयः सच साच साच सच ताः आलम्ब्य खेलन्त्यमुम्। एतादृशम् अपि लोके दृश्यते यत् सर्वम् एकत्र समन्वितं भवति। एतादृशाः उपक्रमाः एकत्र यत्र शास्त्रपण्डिताः वेदपण्डिताः सम्मान्यन्ते, तस्मिन्नेव दिने काव्यनिपुणाः नाट्यविदः अपि सम्मानयिष्यन्ते। तेषां स्पर्धाः अत्र भविष्यन्ति। स्पर्धापि जयाजयभावेन नास्ति, केवलं स्वकौशलप्रदर्शनार्थं भविष्यति। तेन जागरूकता अस्मिन् क्षेत्रे आगमिष्यति। संस्कृतभाषायाः तन्निबद्धशास्त्राणां काव्यानां च सर्वतः प्रसरो भविष्यति। तेन अस्माकम् इयं सनातनी परम्परा, तत्र च परिपाल्यमानोऽयं समाजः सततं श्रेयः परम्पराभिः समेधिशीयास्ताम् इत्याशास्य अस्य महोत्सवस्य औपचारिकम् उद्घाटनम् उद्घोषयन् भवतः सर्वान् अपि धन्यवादैर्महयित्वा विरमामि। धन्यवादः। प्रोफेसर राजारामशुक्लमहोदयेभ्यः धन्यवादाः समर्प्यन्ते। सर्वे भवन्तः जानन्ति एव यत् इदं दिनं शिक्षकदिनमिति ख्यातम्। अतः अस्माभिः पूर्वं सङ्कल्पितः आसीत्, सङ्कल्पः कृतः अस्मिन् दिवसे कश्चन शिक्षकः सम्मानयोग्यः भवेत् इति। तदा अस्मत्श्रुतिपथमागताः एते शिवराम अग्निहोत्री महाभागाः, एते चामराजकलाशालायां प्राध्यापकरूपेण आसन् अद्वैतवेदान्तविभागे। एतेषां विषये बहु न वच्मि। तत्र मालविकाग्निमित्रे कालिदासः एवम् उवाद, श्लिष्टा क्रिया कस्यचिदात्मसंस्था सङ्क्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु सशिक्षकाणां धुरिप्रतिष्ठा पयितव्ये एव इति। वस्तुतः विचार्यमाणे सति कालिदासस्य उक्तेः सार्थक्यम् एतेषां जीवने तावत् पश्यामः। अतः इदानीं तेषां सम्माननकार्यक्रमः कृपया कुर्वन्तु इति वेदिकायाम् उपस्थितान् सर्वान् प्रार्थयामि।
सम्प्रति शिवराम अग्निहोत्री महाभागान् प्रार्थये द्वित्रैः वाक्यैः अस्मान् अनुगृह्णन्तु इति। अयि भो मान्याः संस्कृतविश्वविद्यानिलयस्य अध्यक्षाः, एवमेव राजारामशुक्लमहोदयाः वैदिकदर्शनविभागस्य मुख्यस्थाः, मम आत्मीयकुलसचिवः एम् के श्रीधरमहोदयाः, अन्ये च सभायां विद्यमानाः आत्मीयव्यक्तयः। मया एतादृशसत्कारस्य अपेक्षा न कृता, यतः मम गुरुः धारवाड भालचन्द्रशास्त्रीमहोदयः पूर्वम् उक्तवान् यत् सत्कारेण अहङ्कारः वर्धते, तस्मान् मास्तु इति। किन्तु सर्वेषाम् अध्यापकानां कृते अयं सत्कारः क्रियते इति सम्भाव्य अध्यापकस्य एकदेशभूतस्य मम अत्र आगमनं। मम वृत्तिप्राप्तिकाले एकदा अस्यां संस्कृतकलाशालायाम् अहं तथैव महाबलेश्वरभट्टमहोदयाः मंजुनाथशर्माणश्च कलाशालायाः पुरतः विद्यमान पाषाणपीठे उपविशन्तः वार्तालापं कुर्वन्तः वयम् आसम्। तस्मिन्नेव समये तत्कालीन महामहोपाध्याय बिरुदावली विभूषिताः रङ्गनाथशर्माणः प्रथमतः मां दृष्ट्वा आहूय उक्तवन्तः, अस्यां संस्कृतपाठशालायां महान् ग्रन्थभण्डारः वर्तते, विवाहात् पूर्वम् एकवारं यद्यत् अनुभवगोचरं भवेत् तत्सर्वमपि अध्येतुम् अवकाशः वर्तते। मया 10 वारम् अधीतं, भवान् एकवारं यदि अभ्यासं करोषि तर्हि अत्यन्तं प्रमोदस्थानं भवेत् इत्युक्तं तैः। बहुशः भवन्तः तत्कालीन अध्यापकाः विद्यार्थिनश्च जानन्त्येव मम अध्यापकवृत्तिवेलायां विरामकालः तत्र साहित्यभण्डारे एव विनियुक्तः आसीत्। कालिदासस्य एकं श्लोकं स्मरामि, प्रजानां विनयाधानादिति। मया एवं परिवर्तितं, छात्राणां विनयाधानात् रक्षणात् भरणादपि सपिता पितरस्तेषां केवलं जन्महेतवः। बहुशः एतत् गुरोः लक्षणं भवितुमर्हति इति मन्ये। अन्यच्च वयं सर्वे भावयामः, छात्राः अत्यन्तं मूढाः, मत्सान्निध्यादेव सः विद्वान् अभूत् इति। एतत् सर्वथा असत्यमेव। यदि अंगारे सूक्ष्मरूपेण तेजः न स्यात् तत्र अग्निः न जायते। छात्राणां व्यक्तिस्वभावे एव ज्ञानदीपः सूक्ष्मतया वर्तते, तस्य अभिवृद्धिजनकाः वयम् इति भावयामः। तत्र एकं श्लोकम् उदाहरामि। शुश्रूषा श्रवणञ्चैव
ಗ್ರಹಣಂ ಧಾರಣಂ ತಥಾ ಊಹಾಪೋಹಾರ್ಥ ವಿಜ್ಞಾನಂ ತತ್ವಜ್ಞಾನಂಚ ಧೀಗುಣಾಃ ಕಥಂ ಅಧ್ಯಾಪನೀಯಂ ಅಧ್ಯಾಪಕೇನ ಕಥಂ ಪ್ರಯತ್ನಃ ಕರಣೀಯಃ ಏತೆ ಸರ್ವೇ ವಿಷಯಾಃ ತಸ್ಮಿನ್ನೇವ ಶ್ಲೋಕೆ ಸಮ್ಯಕ್ ಉಕ್ತಾಃ ಇತಿ ಭಾವಯಾಮಿ. ಬಹುಶಃ ಕಲಾಶಾಲಾಯಾಂ ವಿದ್ಯಮಾನಾಃ ಯೇ ಛಾತ್ರಾಃ ತತ್ಕಾಲೀನಾಃ ಸರ್ವೇ ಮಮ ಅತ್ಯಂತ ಪ್ರಿಯಶಿಷ್ಯಾಃ ಆಸನ್, ನ ಕೇವಲಂ ವೇದಾಂತ ವಿಭಾಗಸ್ಯ. ಯಸ್ಮಾತ್ ಯಸ್ಮಿನ್ ಕ್ಷಣೆ ಛಾತ್ರಃ ಮಮ ಏತತ್ ಸಾಹಾಯ್ಯಂ ಅವಶ್ಯಕಮಿತಿ ಅಪೇಕ್ಷೇತ ತಸ್ಮಿನ್ ಕ್ಷಣೆ ಮಯಾ ತಸ್ಯ ಸಾಹಾಯ್ಯಂ ಕೃತಂ ಇತಿ ಪರಿಭಾವಯಾಮಿ. ಬಹುಶಃ ತತ್ಕಾಲೀನ ಛಾತ್ರಾಃ ಜಾನಂತ್ಯೇವ ಯದಾ ನಿವೃತ್ತಿರಭೂತ್ ತದನಂತರಂ ಏಕಸ್ಮಿನ್ ಸಂದರ್ಭೇಪಿ ಕಲಾಶಾಲಾಂ ನ ಪ್ರವಿಷ್ಟೋಹಂ 10 ವರ್ಷೇಭ್ಯಃ. ಯಸ್ಮಾತ್ ನಿವೃತ್ತಿರ್ನಾಮ ಮನಸ್ಸಂತೋಷಜನಕಾಯೈವ ನಿಶ್ಚಿತಃ ನ ತು ರಾಜಕೀಯ ವಿಷಯಸ್ಯ ಪ್ರವೇಶಾಯ ಇತ್ಯಾಲೋಚ್ಯ ಕೇವಲಂ ಆಧ್ಯಾತ್ಮಿಕ ಚಿಂತನಂ ಕೇವಲಂ ಭಗವತ್ಪಾದಾನಾಂ ವಿಷಯೇ ಏವ ಉಪನ್ಯಾಸಃ ನ ತು ಲೌಕಿಕ ವಿಷಯಸ್ಯ ಸಂಪರ್ಕಃ ಭವೇದಿತಿ ದೃಷ್ಟ್ಯಾ ನಾನ್ಯಸ್ಯ ವಿಷಯಸ್ಯ ವಿಷಯೇ ನ ಪ್ರವೇಶಯಾಮಿ ಇತಿ ನಿರ್ಣೀಯ ಶುದ್ಧ ಭಾವನೆಯ ಸನ್ಮಾನಾದಿಕಂ ನಾನುಪೇಕ್ಷ್ಯ ಅಹಂ ಜೀವಿಷ್ಯಾಮಿ. ಅಧುನಾ ಅಸ್ಮಿನ್ ದಿನೇ ಏವ ತತ್ರ ಭವತಾಂ ವಿಶ್ವವಿದ್ಯಾನಿಲಯಸ್ಯ ಅಧ್ಯಕ್ಷಾನಾಂ ಕೃತೆ ಏಕಃ ಗ್ರಂಥಃ ಸಮರ್ಪಿತಃ ವರ್ತತೆ. ಸಮಗ್ರ ಯಜುರ್ವೇದಃ ಕಾಂಡಾತ್ಮಕರೂಪೇಣ ಅಧುನಾ ನಿರ್ಮಿತಃ ವರ್ತತೆ. ಯತ್ ಯಃ ಸಾರಸ್ವತಪಾಠಃ ಅಸ್ತಿ ಸಹ ಸರ್ವೇಷಾಂ ಮಂತ್ರಾಣಾಂ ಸರ್ವೇಷಾಂ ಯಾಗಾನಾಂಚ ಯತ್ರ ಕುತ್ರಾಪಿ ಸಂಯೋಜಿತಃ ವರ್ತತೆ. ಅಸ್ಮಾಕಂ ಉಪಾಕರ್ಮ ಸಂದರ್ಭೆ ಕಾಂಡರ್ಷಿ ತರ್ಪಣಾದಿಕಂ ಕ್ರಿಯತೆ ತಾದೃಶರೂಪೇಣೈವ ವೇದ ವಿಭಾಗಃ ಕರಣೀಯಃ ಇತಿ ದೈವರಾತ ಮಹೋದಯಾನಾಂ ಆಶಯ ಆಸೀತ್. ತದಾಶಯಮನುಸೃತ್ಯ ಅಧುನಾ ಸಹಸ್ರಾಧಿಕಪುಟಪರಿಮಿತಂ ಸಮಗ್ರಂ ವೇದಭಾಗಂ ಮಯಾ ಏಕೇನೈವ ಗಣಕಯಂತ್ರೆ ಮಮ ಅಂಗುಲ್ಯಾ ಏವ ಮುದ್ರಾಪಿತಃ ವರ್ತತೆ. ತತ್ರ ತದಪಿ ಉತ್ತರತ್ರ ಪ್ರಕಟನಂ ಭವಿಷ್ಯತಿ ಇತಿ ಭಾವಯಾಮಿ. ತತ್ರ ರಾಜಸೂಯಃ ಅಗ್ನಿಹೋತ್ರಃ ತಥೈವ ಅಶ್ವಮೇಧ ಏತೆ ಸರ್ವೇ ವಿಭಾಗಾಃ ಸ್ವತಂತ್ರಂ ವಿಭಕ್ತಾಃ ವರ್ತಂತೆ. ತದನಂತರಮೇವ ತಸ್ಯ ಬ್ರಾಹ್ಮಣಮಪಿ ಸಮ್ಯಕ್ ವಿನಿಯುಕ್ತಂ ವರ್ತತೆ. ತಥೈವ ಸರ್ವೇ ಮಂತ್ರಾಃ ಯತ್ರ ಯತ್ರ ಅನುಷಂಗ ಪ್ರತೀಕ ಮಾತ್ರೇಣ ನಿರುಕ್ತಾಃ ತೇ ಸರ್ವೇ ಮಂತ್ರಾಃ ಭಾಷ್ಯಂ ಸಮ್ಯಕ್ ಅನುಭೂಯ ಸಮ್ಯಕ್ ಪರಿಪೂರ್ಣತೆಯ ವಿನಿಯುಕ್ತಾಃ ವರ್ತಂತೆ. ಉತ್ತರತ್ರ ಬಹುಶಃ ಪುಸ್ತಕರೂಪೇಣ ಭವೇದಿತಿ ಭಗವತಃ ಶಂಕರ ಭಗವತ್ಪಾದಸ್ಯ ಅನುಗ್ರಹೇಣ ಇತಿ ಭಾವ್ಯ ಮಮ ಆಹೂಯ ಭವತಾಂ ಸಂತೋಷಾಯ ಸತ್ಕಾರಃ ಕೃತಃ. ಭವತಾಂ ಸಂತೋಷಃ ವರ್ಧತಾಂ ಇತಿ ಸದ್ಗುರುಂ ಪ್ರಾರ್ಥ್ಯ ವಿರಮಾಮಿ. ಶುಭಾನ್ ಧ್ಯಾಯಂತಿ ಯೇ ಕಾಮಾನ್ ಗುರುದೇವ ಪ್ರಸಾದಜಾನ್ ಇತರಾನ್ ಆತ್ಮಪಾಪೋತ್ಥಾನ್ ತೇಷಾಂ ವಿದ್ಯಾ ಫಲಿಷ್ಯತಿ. ಇದಂ ಸುದಿನಮಸ್ಮಾಕಂ ಪ್ರಾತಸ್ಮರಣೀಯಾನಾಂ ಭಾರತಾಧ್ಯಕ್ಷಾಣಾಂ ಸರ್ವಪಲ್ಲಿ ರಾಧಾಕೃಷ್ಣನ್ ಮಹೋದಯಾನಾಂ ಸದಾಶಯೇನ ಶಿಕ್ಷಕದಿನಂ ಅಸ್ಮಾಭಿಃ ಸರ್ವೈಃ ಆಭಾರತಂ ಆಚರ್ಯತೆ. ಅದ್ಯ ಇದಂ ಶಿಕ್ಷಕದಿನಂ. ಪ್ರಾಚೀನೆ
काले अस्माकं परम्परायां नासीत् शिक्षकः, आचार्यः आसीत्, आचार्यः अन्तेवासी च। एवञ्च आचार्य अन्तेवासी परम्परा उपनिषत्परम्परा अस्माकं देशे आसीत्। आचार्यस्तु गतः इदानीम्, आचिनोति हि शास्त्रार्थान् स्वयम् आचरते यस्तु तादृशस्तु आचार्यः कुत्र लभ्यते। अन्तेवासिनः गताः, आचार्यस्तु गतः। तदनन्तरपरम्परा गुरुशिष्यपरम्परा। कश्चित् गुरुः तस्य अनुशासने स्थितः शिष्यः, यथा द्रोणस्य शिष्यः एकलव्यः, कर्णः। एवञ्च गुरुशिष्यपरम्परा समासीत्, सापि परम्परा लुप्ता। इदानीं का परम्परा? टीचर् एण्ड् स्टूडेण्ट् परम्परा। शिक्षकः छात्रश्च, एवञ्च अध्यापकः अध्येता च। एवञ्च क्रमशः सम्बन्धे, आचार्य अन्तेवासिनोः सम्बन्धे शैथिल्यम् अस्माभिरनुभूयते। यद्यपि आचार्यपरम्परा काचित् अस्ति चेत् भारते केवलं परम्परात्रये, एका परम्परा वेदपरम्परा, वैदिकपरम्परा, शास्त्रपरम्परा, संस्कृतपरम्परा। द्वितीया परम्परा नाट्यपरम्परा। नाट्यं गुरु तत्र आचार्यं यतः स्वयम् आचरते, तत्र आचार्यः स्वयं दर्शयति। एवं सङ्गीतशास्त्रं च, सङ्गीतादिकलासु, नाट्यादिकलासु, कलापरम्परायाम् आचार्यान्तेवासी परम्परा अधुनापि वर्तते। शास्त्रपरम्परायाम् आचार्यान्तेवासी परम्परा अधुनापि अस्ति। अस्माभिः शिक्षकदिनं नाचरणीयम्, आचार्यदिनम् आचरणीयम्। इदम् आचार्यदिनम् अस्माकं संस्कृतविश्वविद्यालयस्य आचार्यदिनं। वयम् आचार्यान् पूजयामः। तादृशाः आचार्याः भवन्ति शिवराम अग्निहोत्रिमहोदयाः। ते च प्रवृत्तजीवनान् निवृत्ताः, परन्तु वेदान्तान् न निवृत्ताः। वेदान्तेषु प्रवृत्ताः एव सन्ति सर्वदा। तादृशाः अस्माभिः सम्प्रार्थिताः अत्र समाहूताः। ते आदौ न अङ्गीकुर्वन् अहं सम्मानं न स्वीकरिष्यामि इत्येव अवोचन्। मया साग्रहं ते सम्प्रार्थिताः। एतत्तु भवतां सम्माननं नाम आचार्यपरम्परायाः सम्माननमिति साग्रहं यदा उक्तं, तैः अङ्गीकृत्य अत्र समागत्य अस्मान् प्रति आशिषः कृताः इति तेषां चरणतले विश्वविद्यालयपक्षतः सर्वेषां पक्षतश्च अस्माकं सहकर्मिणां सर्वेषां पक्षतश्च सप्रणामं साञ्जलिबन्धं विनयान् निवेदयामि। एतस्मिन् कार्यक्रमे अस्माभिः समाहूताः आचार्याः, सुहृद्वर्याः, देशे अङ्गुलिगण्येषु नैयायिकेषु अन्यतमाः आचार्य राजारामशुक्लमहोदयाः, वाराणस्याः विद्वांसः, काशीविश्वनाथस्य प्रसादं स्वीकृत्य अत्र समायाताः। किं नास्ति काश्यां? व्याकरणपरम्परा, सर्वेषां शास्त्राणां परम्परा महती अधुनापि गङ्गा इव प्रवहति। इदानीं मालिन्यं किञ्चित् शोधनीयमस्ति, परन्तु ते तु तादृशगङ्गाप्रवाहे तेषां कुलेपि सर्वे विद्वांसः आसन्। तादृशाः शुक्लमहोदयाः राष्ट्रपतिभिः वेदव्याससम्मानेन भूषिताः युवानः विद्वांसः। यद्यपि तैः उक्तं अहं तु तार्किकः, कथमत्र समाहूतः इति। बुद्ध्या तेषां बुद्धिस्तार्किकी, हृदयं तु रसमयं। तस्मात् हृदयं दृष्ट्वा अस्माभिस्ते समाहूताः। तेषां काव्यस्वरूपम् अत्र आविष्कृतं। तेषां कृते अस्माभिः, ते अत्र शृङ्गगिरिगमनमार्गे सन्ति, कथञ्चित् अस्माभिस्ते गृहीताः, ते अत्र सम्प्राप्ताः इति तानहम् अभिनन्दामि। सगौरवं तेषां कृते धन्यवादान् अर्पयामि। इदञ्च राष्ट्रं समग्रस्य देशस्य, एतद्देशप्रसूतस्य सकाशाद् अग्रजन्मनः स्वंसं चरित्रं शिक्षेरन् पृथिव्यां सर्व मानवाः। इदं च राष्ट्रम् आचार्यस्थानीयं राष्ट्रम्। अद्य किं तादृशं स्थानम् अस्माभिः रक्षितम् इति चिन्तनीया अवस्था, काचित् दशा अत्र वर्तते। आदर्शभूतं स्थानम् अस्माभिः पुनः कल्पनीयं।
तच्च केवलं संस्कृतक्षेत्रेणैव शास्त्रक्षेत्रेणैव सम्भवति इति पुनः सङ्कल्प्य अस्माकं मनसि अद्य एतस्मिन् शुभे अवसरे रूपकोत्सवः अस्माभिः प्रकल्पितः। 20 वर्षेभ्यः प्राक् अत्रैव महोदया डॉक्टर SR लीला महोदया अत्र वर्तते। स्मरामि मम छात्रकालीनानि दिनानि, येषु दिवसेषु मयापि तत्र प्रतिवर्षं नाटकोत्सवे भागः स्वीकृतः। तस्मिन् काले प्रायशः एतस्यां सभायां शतशः जनाः नाटकानि द्रष्टुं समायाताः आसन्। वयं सर्वे स्मरामः तानि दिनानि, स्वर्णमयानि दिनानि तानि आसन्। तादृशानि 20 वर्षेभ्यः सा परम्परा विच्छिन्ना, पुनः सा परम्परा रक्षणीया इति विश्वविद्यालयस्य सङ्कल्पः। अयम् आरम्भः अस्मिन् वर्षे केवलं एकं दिनम् आयोजितम्। अग्रिमवर्षेषु अस्य कार्यक्रमस्य विस्तारं करिष्यामः। तत्र सर्वे भवन्तः सहकुर्वन्ति इति अहं विश्वसिमि। अस्य कार्यक्रमस्य सूत्रधारभूताः अस्माकं कुलसचिवमहोदयाः, संयोजकमहोदयः डॉक्टर मञ्जुनाथभट्टः, अन्ये च मम सहकर्मिणः सर्वे समभिनन्द्यन्ते एतादृशकार्यक्रमस्य समायोजनाय। मया वैयाकरणमूर्धन्याः धर्मवीरमहाभागाः दृष्टाः, विशिष्टाः आचार्याः। व्याकरणशास्त्रपरम्परायां तेषां वैदुष्यं मया गुरुपरम्परायां ते इदानीमपि पाठयन्ति। भवतां स्वागतं करिष्यामः। अन्ये च निर्णायकाः डॉक्टर SR लीला महाभागा, केशवभट्टमहोदयाः, शिवराजप्पमहोदयाः, ते सर्वे निर्णयदानाय अत्र अस्माभिः समाहूताः संस्थिताः। सर्वेषामपि अस्माकं सहकर्मिणाम् अध्यापकानां शुभाभिनन्दनं वितीर्य पुनरेकवारं वितीर्य मम वचनात् विरमामि। स्ववचोभिः मनोहारिभिः अस्मान् अनुगृहीतवन्तः विश्वविद्यालयस्य मान्याः कुलपतयः श्री वरखेडी महाभागाः धन्यवादाः समर्प्यन्ते। कार्यक्रमस्य चरमः भागः वन्दनार्पणम्। आगतान् अत्र काचन पत्रिका वर्तते, कन्नडसंस्कृतित्रैमासिकपत्रिका इति वार्तापत्रनाम्ना प्रसिद्धं। तस्य विमोचनं कुर्वन्तु इति सर्वान् प्रार्थये। वार्तापत्रस्य विमोचनं। सर्वेषां कृते धन्यवादाः समर्प्यन्ते। आगतान् सर्वान् वन्दते अस्माकं विश्वविद्यालयस्य उपकुलसचिवमहोदयः PR पागोजी महोदयः। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै ಶ್ರೀ ಗುರುವೇ ನಮಃ. ಇವತ್ತಿನ ದಿವಸ ಕರ್ನಾಟಕ ಸಂಸ್ಕೃತ ವಿಶ್ವವಿದ್ಯಾಲಯದ ವತಿಯಿಂದ ರಾಜ್ಯ ಮಟ್ಟದ ರೂಪಕೋತ್ಸವ ಹಾಗೂ ವಿಶೇಷವಾಗಿ ಇವತ್ತು ಶಿಕ್ಷಕ ದಿನಾಚರಣೆ ಇರುವ ಪ್ರಯುಕ್ತ ನಮ್ಮ ಹಿರಿಯ ವಿದ್ವಾಂಸರು, ಅದ್ವೈತ ವೇದಾಂತದಲ್ಲಿ ಪ್ರಕಾಂಡ ಪಂಡಿತರು ಆಗಿರ್ತಕ್ಕಂಥ ವಿದ್ವಾಂಸರನ್ನು ಇವತ್ತು ನಾವು ಶಿಕ್ಷಕ ದಿನಾಚರಣೆ ದಿವಸ ಸನ್ಮಾನವನ್ನು ಸಹ ಇಟ್ಕೊಂಡಿದ್ದೇವೆ. ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಸಾರಸ್ವತ ಅತಿಥಿ ವರೇಭ್ಯ ನೈಕ ಶಾಸ್ತ್ರೇಷು ಕೃತಭೂರಿ ಪರಿಶ್ರಮೇಭ್ಯ ವಿದ್ವದ್ಭ್ಯ ಡಾಕ್ಟರ್ ರಾಜಾರಾಮ್ ಶುಕ್ಲ ಮಹೋದಯಭ್ಯ ಪ್ರಾಧ್ಯಾಪಕಭ್ಯ ಅಧ್ಯಕ್ಷವರ್ಯಶ್ಚ ವೈದಿಕ ದರ್ಶನ ವಿಭಾಗ ಕಾಶಿ ಹಿಂದೂ ವಿಶ್ವವಿದ್ಯಾಲಯ ವಾರಣಾಸಿದ್ಯ ಆಗತ್ಯಭ್ಯ ಕರ್ನಾಟಕ ಸಂಸ್ಕೃತ ವಿಶ್ವವಿದ್ಯಾಲಯತಃ ಧನ್ಯವಾದನ್ ಸಮರ್ಪಯೆ. ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಮುಖ್ಯ ಅತಿಥಿಗಳಾಗಿ ಹಾಗೂ ಸನ್ಮಾನಿತರಾಗಿರ್ತಕ್ಕಂಥ ಶಿಕ್ಷಕ ಹಾಗೂ ಸಮಾಜದ ಎಲ್ಲ ವರ್ಗದ ಜನರನ್ನು ಮನಸ್ಸನ್ನು ಗೆದ್ದಿರ್ತಕ್ಕಂಥ ಹಿರಿಯ ವಿದ್ವಾಂಸರು ಆಗಿರ್ತಕ್ಕಂಥ ಅದ್ವೈತ ವೇದಾಂತದಲ್ಲಿ ಪ್ರಕಾಂಡ ಪಂಡಿತರಾಗಿರ್ತಕ್ಕಂಥ ರಾಜ್ಯದಲ್ಲಿ ಹಲವಾರು ಮಠಗಳ ಸ್ವಾಮೀಜಿಗಳಿಗೆ ಪಾಠ ಪ್ರವಚನ ಮಾಡಿರ್ತಕ್ಕಂಥ ನಮ್ಮೆಲ್ಲರ ಹೃದಯವನ್ನು ಗೆದ್ದಿರ್ತಕ್ಕಂಥ ಶಿವರಾಮ್ ಅಗ್ನಿಹೋತ್ರಿ ಅವರು
ಇವತ್ತಿನ ದಿವಸ ಈ ಒಂದು ಶಿಕ್ಷಕ ದಿನಾಚರಣೆಯ ಪ್ರಯುಕ್ತ ನಾವು ಇವತ್ತು ಅವ್ರನ್ನ ಸನ್ಮಾನ ಮಾಡಿದ್ದೇವೆ. ನಮ್ಮೆಲ್ಲ ಶಿಕ್ಷಕ ಬಂಧುಗಳ ಹೃದಯವನ್ನು ಗೆದ್ದಿರ್ತಕ್ಕಂಥವ್ರು, ಅವರನ್ನು ನಾವು ಇವತ್ತಿನ ದಿವಸ ಕರ್ನಾಟಕ ಸಂಸ್ಕೃತ ವಿಶ್ವವಿದ್ಯಾಲಯದ ವತಿಯಿಂದ ಹಾಗೂ ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮದ ವತಿಯಿಂದ ತುಂಬ ಹೃದಯದ ಅವರಿಗೆ ಕೃತಜ್ಞತೆಗಳನ್ನು ನಾವು ಸಲ್ಲಿಸ್ತೀವಿ. ಹಾಗೆಯೇ ಈ ಒಂದು ರೂಪಕೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಆಗಲಿಕ್ಕೆ ಕಾರಣೀಭೂತರಾಗಿರ್ತಕ್ಕಂಥ ಮಾನ್ಯ ಕುಲಪತಿಗಳು ಈ ಒಂದು ರೂಪರೇಷೆಯನ್ನು ಇಟ್ಕೊಂಡು ಇವತ್ತಿನ ರಾಜ್ಯದ ಎಲ್ಲ ಕಾಲೇಜುಗಳಿಂದ ಈ ಒಂದು ರೂಪಕೋತ್ಸವಕ್ಕೆ ತಾವೆಲ್ಲ ವಿದ್ಯಾರ್ಥಿ ಮಿತ್ರರು ಆಗಮಿಸಿದ್ದೀರಿ. ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮದ ಉದ್ಘಾಟನೆಯಲ್ಲಿ ಅಧ್ಯಕ್ಷತೆಯನ್ನು ವಹಿಸಿರ್ತಕ್ಕಂಥ ಡಾಕ್ಟರ್ ಶ್ರೀನಿವಾಸ್ ವರ್ಕೇಡಿ ಮಾನ್ಯ ಕುಲಪತಿಗಳು ಕರ್ನಾಟಕ ಸಂಸ್ಕೃತ ವಿಶ್ವವಿದ್ಯಾಲಯ ಅವರನ್ನು ಈ ಕಾರ್ಯಕ್ರಮದ ಪ್ರಯುಕ್ತ ಹಾಗೂ ತಮ್ಮೆಲ್ಲರ ಪ್ರಯುಕ್ತ ತುಂಬ ಹೃದಯದ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸುತ್ತೇನೆ. ಹಾಗೆಯೇ ಈ ಒಂದು ಸಮಾರಂಭದಲ್ಲಿ ವೇದಿಕೆ ಮೇಲೆ ಉಪಸ್ಥಿತರಿರ್ತಕ್ಕಂಥ ನಮ್ಮ ವಿಶ್ವವಿದ್ಯಾಲಯದ ಕುಲಸಚಿವರಾಗಿರ್ತಕ್ಕಂಥ ಡಾಕ್ಟರ್ ಎಂ ಕೆ ಶ್ರೀಧರ್ ಅವರಿಗೂ ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮದ ಪ್ರಯುಕ್ತ ಹಾಗೂ ತಮ್ಮೆಲ್ಲರ ಪರವಾಗಿ ತುಂಬ ಹೃದಯದ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸುತ್ತೇನೆ. ಹಾಗೆಯೇ ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಪ್ರಚಾರವನ್ನು ನೀಡಿರ್ತಕ್ಕಂಥ ಹಾಗೂ ಈ ಕಾರ್ಯಕ್ರಮದ ನಂತರ ಪ್ರಚಾರ ನೀಡತಕ್ಕಂಥ ಮಾಧ್ಯಮ ಮಿತ್ರರಿಗೆ ವಿಶ್ವವಿದ್ಯಾಲಯದ ಪರವಾಗಿ ಹಾಗೂ ಕಾರ್ಯಕ್ರಮದ ಪರವಾಗಿ ತುಂಬ ಹೃದಯದ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸುತ್ತೇನೆ. ಹಾಗೆಯೇ ಇವತ್ತಿನ ಈ ಒಂದು ಶಿಕ್ಷಕ ದಿನಾಚರಣೆಯಲ್ಲಿ ನಮ್ಮೆಲ್ಲ ಶಿಕ್ಷಕ ಬಂಧುಗಳು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಉಪಸ್ಥಿತರಿದ್ದಾರೆ. ಅವರಿಗೆ ವೈಯಕ್ತಿಕವಾಗಿ ಹಾಗೂ ವಿಶ್ವವಿದ್ಯಾಲಯದ ಪರವಾಗಿ ಈ ಒಂದು ಶಿಕ್ಷಕ ದಿನಾಚರಣೆಯ ಪರವಾಗಿ ತಮಗೆಲ್ಲ ತುಂಬ ಹೃದಯದ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸುತ್ತೇನೆ. ಹಾಗೆಯೇ ರಾಜ್ಯದಿಂದ ಬಂದಿರತಕ್ಕಂಥ ಎಲ್ಲ ಈ ನಾಟಕೋತ್ಸವದಲ್ಲಿ ಭಾಗವಹಿಸ್ತಕ್ಕಂಥ ವಿದ್ಯಾರ್ಥಿ ಮಿತ್ರರಿಗೂ ಹಾಗೂ ಇಲ್ಲಿ ಉಪಸ್ಥಿತರ್ತಕ್ಕಂಥ ಎಲ್ಲ ಬಂಧುಗಳಿಗೂ ಸಂಸ್ಕೃತ ಪ್ರೇಮಿಗಳಿಗೂ ವಿಶ್ವವಿದ್ಯಾಲಯದ ಪರವಾಗಿ ಹಾಗೂ ಕಾರ್ಯಕ್ರಮದ ಪರವಾಗಿ ತುಂಬ ಹೃದಯದ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸುತ್ತೇನೆ. ಮತ್ತೊಮ್ಮೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಈ ಕಾರ್ಯಕ್ರಮದ ಪರವಾಗಿ ತುಂಬ ಹೃದಯದ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸಿ ಹೀಗೆ ಮುಂದೆ ಈ ನಾಟಕೋತ್ಸವ ರೂಪಕೋತ್ಸವ ಪ್ರಾರಂಭ ಆಗ್ತದೆ. ತಾವೆಲ್ಲ ಇದರಲ್ಲಿ ಭಾಗವಹಿಸಿ ತಾವು ಸಹ ಸಂತೋಷ ಪಡಬೇಕಂತ ಹೇಳಿ ಇವತ್ತಿನ ಈ ಒಂದು ಉದ್ಘಾಟನಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಮುಕ್ತಾಯಗೊಳಿಸ್ತೇವೆ. अत्र रूपकाभिनयस्पर्धायां तावत् कश्चन क्रमः अस्माभिः अनुसृतः वर्तते. तत्र आदौ प्रदर्शनं भवति रूपकस्य कर्णभारस्य. SMSP उडुपि कलाशालायाः छात्राः रूपकं प्रदर्शयन्ति. तत्र क्रमः एवं वर्तते. SMSP उडुपि महाविद्यालयः रूपकस्य नाम तु कर्णभारम् इति वर्तते. तत्र द्वितीयः गणः शेषाद्रिपुरं कलाशालायाः गणः द्वितीयः. तत्र तृतीयो गणः जगद्गुरु बसवेश्वर संस्कृतमहाविद्यालयः बेक्किनकल्मठ. चतुर्थः सिद्धगंगा क्षेत्रस्य कलाशालायाः स्पर्धिगणः. पंचमः कालभैरवेश्वर संस्कृतवेद आगम महाविद्यालयस्य छात्राः कादम्बिनीहरणम् इति रूपकं प्रदर्शयन्ति. षष्ठः राष्ट्रीय संस्कृत संस्थानं राजीव गांधी परिसरः शृंगेरी. सप्तमः चन्नेनहಳ್ಳಿ गुरुकुलं वेदविज्ञान गुरुकुलम् इति. अस्माकं वीरा उत्तरे भवन्तु इति रूपकं प्रदर्शयन्ति. अष्टमः श्रीमन्महाराजा संस्कृतकलाशाला मैसूर. तत्र नवमः होन्नाळि संस्कृतमहाविद्यालयः. दशमस्तु पूर्णप्रज्ञाविद्यापीठं बेङ्गलूरु. ततः PES कलाशाला बेङ्गलूरु. द्वादशस्थानमापन्नः सोन्दा स्वर्णवल्ली कलाशालायाः स्पर्धिगणः. त्रयोदशस्थाने वर्तन्ते उम्मच्गी कलाशालायाः छात्राः. इत्युक्ते तैः एकचक्रम् इति रूपकं तावत् प्रदर्शयिष्यते. एवञ्च यथावकाशेन क्रमे तावत् कदाचित् भेदः स्यात्, क्रमः व्यत्यस्तः स्यात्. यतोहि अस्माभिः किञ्चित्
परिवर्तनं कृतम् अत्र। अपि च स्पर्धानियमेषु किञ्चित् परिवर्तनं वर्तते। पूर्वं तावत् समयः निर्दिष्टः आसीत् 40 निमेषाः इति, इदानीं किञ्चित् परिवर्तितं 30 निमेषाः एव। इदानीं साक्षात् रूपकस्य आरम्भः कर्णभारम् SMSP उडुपि कलाशालायाः छात्राः कर्णभारं नामकं रूपकं प्रदर्शयन्ति। तदर्थम् अस्याः रूपकस्पर्धायाः चरमफलदातारः भवन्तु इति डॉक्टर SR लीला महाभागाः प्रार्थ्यन्ते। अपि च विद्वान् नरहरिभट्टाः, डॉक्टर शिवराजप्प महोदयाः प्रार्थ्यन्ते। कृष्णं वन्दे जगद्गुरुं श्रीगुरुभ्यो नमः। वयं श्रीमन्मध्वसिद्धान्तप्रबोधकसंस्कृतस्नातकोत्तर अध्ययनकेन्द्रतः आगतवन्तः। अस्माभिः इदानीं भासकविना विरचितं कर्णभारम् इति नाटकम् अभिनीयते। कथावस्तु सर्वेषामपि ज्ञातमेव। अस्माकं गुरवः अस्माकं मार्गं प्रदर्शितवन्तः। तत्रापि विशेषतः षण्मुखहेब्बारमहाभागः एवं महेशभट्टमहाभागः बहु सहायं कृतवन्तः। इदानीम् अस्माभिः कर्णभारम् इति नाटकम् अभिनीयते।
पुष्कुली लड्डुकादिषु आचार्यया स्थापितानि परन्तु मम कनीयानात्मजः एतज्ज्ञात्वा रहसि मोदकं खादमानः मया दृष्टः अनुपदमेव तावन्तं तम् अनुधावन् इहागतोऽस्मि। एतावति दिनानि मनः खिन्नमिव आसीत्। तत्राप्यस्ति कारणं व्रतार्थमाकारितेभ्यः सत्पात्रेभ्यः दानदक्षिणादिकं यथाविधि विश्राणितं मया। अल्पीयस्येव काले अतीते आगतः कश्चन स्फुरद्रूपी वर्चस्वी अतिथिः सत्कारे च अवसिते तेनाहं पृष्टः। आतिथेय काङ्क्षामि तव कर्णकुण्डलयुगलम् इति। पित्रा प्रीत्या दत्तम् एतावतं कालं मया धृतम्। अतिथेः अनिरीक्षितवचनेन मनः भावाकुलमभूत्। तथापि तद्वितीर्णम्। भावाः खलु दुरुन्मूलाः। एवं दृढं विचारयतो मम मनसि प्रतिग्रहीतुरिष्टमेव देयं न तु दातुः इति तत्त्वमुन्मिषितम्। सम्प्रति साधु समाहितोऽस्मि। अद्य खलु कर्नाटक संस्कृत विश्वविद्यालयेन आयोजितो रूपकोत्सवः। पुरतः दृश्यन्ते रसिकशिखामणयः विद्वत्तल्लजाः। एतेषां पुरतः रूपकस्य प्रदर्शनं नाल्पस्य तपसः फलम्। कालिदासेनापि स्तुतस्य भासमहाकवेः नाम को वा सहृदयो न जानाति। तस्मात् भासमहाकविप्रणीतं पूर्णभारं विद्याख्यं रूपकम् अधुना अभिनीयते। एवम् आर्यमिश्रान् विज्ञापयामि। अये मयि विज्ञापनव्यग्रे शब्दैव श्रूयते। अंग पश्यामि। भोः निवेद्यतां महाराजाय अंगेश्वराय। भवतु विज्ञातं संग्रामे तुम्बे जाते कर्णाय कलिताञ्जलिः निवेदयति सभ्रान्तो भृत्यो दुर्योधनानुज्ञया। भवतु पश्यामः किं भवति इति। निवेद्यतां महाराजाय अंगेश्वराय युद्धकाला उपस्थिता इति करितुरगरतस्तैः पार्थकेतोः पुरस्तात् त्वरितनुपतिसिंहैः सिंहनादं कृतोद्य त्वरितमरिनिनादैः दुस्सहालोकवीरान् प्रस्थिता नागकेतुः। अयमङ्गराजः समरपरिचरपरिवृतः शल्यराजेन सह स्वभवनान् निष्क्रम्य इत एवाभिवर्तते। भोः किं नु खलु युद्धोत्सव प्रमुखस्य दुष्टपराक्रमस्य अपूर्वोऽयं दयपरितापः। एष हि अत्युग्रदीप्तविशदः समरेऽग्रगण्यः शौर्ये च सम्प्रति सशोकमुपैति धीमान् प्राप्ते समये घनराशिरुद्धः सूर्यस्वभावरुचिमान् इव भाति कर्णः। भवतु यावत् अपसर्पामि।
दक्षभूताः सम्प्राप्ताः क्षितिपतयः सजीवशेषाः कर्तव्यं रणशिरसि प्रियं करुणां द्रष्टव्यः यदि स भवेत् धनञ्जयो मे शल्यराजा यत्र स अर्जुनः तत्रैव चोद्यतां मम रथः पाढम् शल्यराजा पश्यतु पश्यतु अहोनु खलु अन्योन्य शस्त्र विनिपात निकृत्त गात्र योधाश्व वारण रथेषु महाहवेषु धान्तक प्रतिम विक्रमिणो ममापि वैधुर्यमापतति चेतसि युद्धकाले भोः कष्टम् पूर्वं कुन्त्यां समुत्पन्नः दैव दुर्विपाकात् मन्दभाग्यास्मि दैव दुर्विपाकात् मन्दभाग्यास्मि अये वत्सक पातकिन्यापि मम हस्ते सुखं शयितोऽसि अपि त्वं जानासि कथं ते जन्म सम्पन्नम् इति पूर्वं कदाचित् मत्कृतया शुश्रूषया आवर्जितहृदयो दुर्वासाः विशिष्टं मन्त्रग्रामं माम् उपदिदेश यस्य जपावसरे स्मृतेन देवेन सन्ततिर्भवति बाल्यसहजेन कुतूहलेन मन्त्रग्रामं परीक्षितुमनाः सूर्यं मनसा स्मरन्तम् अजपम् मन्त्रबलात् कवचकुण्डलसनाथं विरोचनरोचिषं त्वां प्राप्तास्मि यदि कन्याहं त्वां पुरे पालयिष्यामि तदा नूनं वचनीया भविष्यामि हा वत्स निद्रायामपि मन्दं हसन्तं त्वां वज्रकठिनस्वान्तः नृशंसोऽपि न त्यजति किमहं अबला शक्तयान्ते मातृभूता पुरतो दृश्यते त्वदपाङ्गगौरनीरा अश्वाभिधाना तरङ्गिणी अये भगवति अश्वे त्वदुत्सङ्गे विसृजामि पुत्रकमिमं त्वदुत्सङ्गे विसृजामि हा वत्स त्वमात्मीयेन पयसा मातेव लालयन्ति एनं सुरक्षितं विधेहि वत्स राधेय इति विश्रुतः युधिष्ठिरादयस्ते मे यवीयांसस्तु पाण्डवा अयं सकालः क्रमलब्धशोभनो गुणप्रकर्षो दिवसोऽयमागतः निरर्थमस्त्रञ्च मया हि शिक्षितं पुनश्च मातुः वचनेन न प्रयुज्येत प्रयुक्तमस्त्रम् पुनश्च मातुः
वचनेन वारितः आ शल्यराज श्रूयतां तावत् मम अस्त्रस्य वृत्तान्तः ममाप्यस्ति कौतूहलम् एनं वृत्तान्तं श्रोतुं पूर्वमेवाहं जामदग्न्यस्य सकाशं गतवानस्मि ततस्ततः विद्युल्लता कपिलतुङ्गजटाकलापम् उद्यत्प्रभावलयिनं परशुं दधानम् विद्युल्लता कपिलतुङ्गजटाकलापम् उद्यत्प्रभावलयिनं परशुं दधानं क्षत्रान्तकं मुनिवरं भृगुवंशकेतुं गत्वा प्रणम्य निकटे निभृतस्थितोऽस्मि गत्वा प्रणम्य निकटे निभृतस्थितोऽस्मि किं कारणम् आगतोऽसि? भगवन्, अस्त्रविद्यामभ्यसितुं तत्र भवतः सन्निधिं प्राप्तोऽस्मि। अनुग्रहाण। विहितद्रोहेण सहस्रबाहुना बाहुजकुलायैव नितान्तं क्रुध्यामि। मन्ये त्वमपि जानासि इमम् उदन्तम्। नाहं क्षत्रियः अपि तु द्विजातिरस्मि। वत्स गुरुवर्या, यद्येवं बाढं त्वाम् उपदिशामि अस्त्रविद्याम्। अनुगृहीतोऽस्मि गुरुवर्या। फलकुसुमसुविदाद्याहरणाय आननं प्रस्थितः अस्मि। त्वमपि माम् अनुसर। यथा दिशति गुरुवर्या। वत्स, श्रान्तोऽस्मि। अटव्याम् अटनेन मुहूर्तं यावत् तव उत्सङ्गे शिरोनिधाय विश्रान्तो भवामि। यथा भगवान् इच्छति। प्रतिष्ठया वर्धमानोऽस्मि। अनन्यसुलभोऽयम् ईदृशो गुरुसेवावसरः। महो आ
कदापि ब्राह्मणे एतादृशं वेदनाक्षमत्वं सम्भवति। अस्त्रविद्याम् अभ्यससि अते दुरुपायः फले ग्रहिर्भवति। खण्डितवृत्त शापः। अहो कष्टमभिहितं तत्र भवता। शल्यराज, परीक्षामहे तावत् अस्त्रस्य वृत्तान्तम्। किन्नु खल्विदम् एतान्यस्त्राणि निर्वीर्याणि इव लक्ष्यन्ते। अपि च इमे हि दैन्येन निमीलिते क्षणाः मोस्खलन्तो विवशास्तुरङ्गमाः। गजाश्च सप्तच्छददानगन्धिनः निवेदयन्तीव रणे निवर्तनम्। शङ्खदुन्दुभयश्च निःशब्दाः। अहो कष्टं किं न खल्विदम्। शल्यराज, अलम विषादेन हतोऽपि लभते स्वर्गं चित्वा तु लभते यशः। उभे बहुमते लोके नास्ति निष्फलतारणे, नास्ति निष्फलतारणे। अपि च इमे हि युद्धेष्वनिवर्तिताशाः हया सुपर्णेन समानवेगाः। श्रीमत्सु काम्बोजकुलेषु जाताः रक्षन्तु मां यद्यपि रक्षितव्यम्। अक्षयोस्तु गोब्राह्मणानाम्, अक्षयोस्तु पतिव्रतानाम्, अक्षयोस्तु युद्धेष्वपराङ्मुखानां यौधपुरुषाणाम्। अक्षयोस्तु मम प्राप्तकालस्य। एष भोः प्रसन्नोऽस्मि, प्रसन्नोऽस्मि। समरमुखमसह्यं पाण्डवानां प्रविश्य प्रथितगुणगणाढ्यं धर्मराजं च भद्रा मम शरवरवेगैरर्जुनं पातयित्वा वनमिव हतसिंहं सुप्रवेशं करोमि। शल्यराज, यावत् रथमारोहावः पाढम्। शल्यराज, यत्रासावर्जुनः तत्रैव चोद्यतां मम रथः। भो कर्ण महत्तरां भिक्षां याचे। अये वीर्यवान् शब्दः। श्रीमानेश न केवलं द्विजवरो यस्मात् प्रभावो महान् आकर्ण्य स्वरमस्य धीरनिनदम् चित्रार्पितांगा इव उत्कर्णस्तिमिताञ्छिताग्रवलितग्रीवार्पिताग्राननाः तिष्ठन्त्यस्ववशाङ्गयष्टि सहसा यान्तो ममैते हया। आहूयतां सह विप्रः। नहि अहमेव आह्वयामि। इतः भो मेघाः सूर्येणैव निवर्त्य गच्छन्तु भवन्तः। भगवन् इतः
यातः कृतार्थगणनामहमद्यलोके राजेन्द्रमौलिमणिरञ्जितपादपद्मः विप्रेन्द्रपादरजसा तु पवित्रमौलिः कर्णो भवन्त महमेश नमस्करोमि यदि दीर्घायुर्भवेदिति वक्ष्ये दीर्घायुर्भविष्यति, यदि न वक्ष्ये मूढ इति मां परिभवति। तस्मात् उभयं परिहृत्य किं न खलु वक्ष्यामि। भवतु दृष्टं भो कर्ण, सूर्य इव चन्द्र इव हिमवान् इव सागर इव तिष्ठतु ते यशः। भगवन्, किं न वक्तव्यं दीर्घायुर्भवेति, अथवा एतदेव शोभनं, यतः धर्मो हि यत्नैः पुरुषेण साध्यो भुजङ्गजिह्वाच्चपलानृपश्रियः तस्मात् प्रजापालनमात्रबुद्ध्या हतेषु देहेषु गुणाधरन्ते। भगवन्, किमिच्छसि? किमहं ददामि? महत्तरां भिक्षां याचे। महत्तरां भिक्षां प्रदास्ये श्रूयन्तां मद्विभवाः। गुणवदमृतकल्पक्षीरधाराभिवर्षे द्विजवररुचितन्ते तृप्तवत्सानुयात्रम् तरुणमधिकमर्थिप्रार्थनीयं पवित्रं विहितकनकशृङ्गं गोसहस्रं ददामि। गोसहस्रमिति मुहूर्तकं क्षीरं पिबामि। नेच्छामि कर्ण, नेच्छामि। अनेकान् हयान् ददामि। अश्व इति मुहूर्तमारोहामि। नेच्छामि कर्ण, नेच्छामि। अपर्याप्तं कनकं ददामि। गृहीत्वा गच्छामि। नेच्छामि कर्ण। तेन हि जित्वा पृथिवीं ददामि। पृथिव्या किं कार्यम्? तेन हि अग्निष्टोमफलं ददामि। अग्निष्टोमफलेन किं कार्यम्? तेन हि मच्छिरो ददामि। न भेतव्यं, न भेतव्यं, प्रसीदतु भवान्, अन्यदपि श्रूयताम्। अङ्गैः सहैव जनितं मम देहरक्षा देवासुरैरपि न भेद्यमिदं महास्त्रैः देयं तथापि कवचं सह कुण्डलाभ्यां प्रीत्या मया भगवते रुचितं यदि स्यात्। ददातु कर्ण, ददातु। अंगराजा, ददातव्यं, ददातव्यं। शल्यराजा, अलम् अलम् वारयितुं, यतः शिक्षाक्षयं गच्छति कालपर्ययात् सुबद्धमूलानि पतन्ति पादपा जलं जलस्थानगतं च शुष्यति हुतं च दत्तं च तथैव तिष्ठति।
क्षम्यतां समयः सञ्जातः। ಅಂತ ಗೃಹೀತೇತೆ पूर्वमेव अर्जुन विजयार्थं सर्वदेव क्षम्यतां समयः सञ्जातः वर्तते। मया अनुष्ठितम् अहमपि ऐरावतमारुह्य अर्जुन कर्णयोः द्वन्द्वयुद्धं पश्यामि। कर्णभारम् अवसितं लोकाः समस्ताः इतोपि समयः न दीयते, क्षम्यताम्। शल्यराज अग्रिमः स्पर्धिगणः भोः समापयन्तु। क्षमां याचे। अभिनयार्थं तावत् 30 निमेषाः इति अस्माभिः निश्चितः वर्तते समयः। अग्रिमः स्पर्धिगणः सिद्धाः भवेयुः, गणस्य छात्राः सिद्धाः भवेयुः। मध्यमव्यायोगः अग्रिमं रूपकं मध्यमं व्यायोगः इति। ರಸಿಕ ಮಹಾಜನರ ಗಮನಕ್ಕೆ, ನಾವು 40 ನಿಮಿಷಗಳ ಕಾಲ ನಾಟಕದ ಸಿದ್ಧತೆಯನ್ನು ಮಾಡಿದ್ವಿ. ಆದರೆ ಇಲ್ಲಿ ಬಹು ತಂಡಗಳಿರುವ ಕಾರಣ ಅಂತಿಮ ಹಂತದಲ್ಲಿ ಅಲ್ಲಿಗೆ ನಿಲ್ಲಿಸಬೇಕಾಯಿತು. ಇದನ್ನು ಎಲ್ಲ ಪ್ರೇಕ್ಷಕ ಮಹಾಜನರು ಸಹ ಮನ್ನಿಸಬೇಕಾಗಿ ವಿನಂತಿ. ಸಹೃದಯರಲ್ಲಿ ವಿನಂತಿ, ನಾಟಕಕ್ಕೆ ಮೊದಲು ನಿಶ್ಚಿತವಾದಂತಹ ಸಮಯ 40 ನಿಮಿಷ ಅಂತಿತ್ತು. ಆದರೆ ಸಮಯಾಭಾವದಿಂದ ಈಗ ನಾವು ಅದನ್ನು ಕಡಿಮೆಗೊಳಿಸಿದ್ದೇವೆ, 30 ನಿಮಿಷ ಮಾತ್ರ. 25 ನಿಮಿಷ ಆದ ತಕ್ಷಣ ಒಂದು ವಾರ್ನಿಂಗ್ ಬೆಲ್ ಆಗುತ್ತೆ. 5 ನಿಮಿಷದ ಅಭ್ಯಂತರದಲ್ಲಿ ನಾಟಕವನ್ನು ಉಪಸಂಹಾರ ಮಾಡಬೇಕು, ನಾಟಕದ ಉಪಸಂಹಾರವನ್ನು ಮಾಡಬೇಕು ಅಂತ ಎಲ್ಲರಲ್ಲೂ ಕ್ಷಮೆ ಯಾಚಿಸುವುದರ ಮೂಲಕ ಕೇಳ್ಕೊಳ್ತಾ ಇದ್ದೇನೆ. ವಕ್ರತುಂಡ ಮಹಾಕಾಯ ಕೋಟಿ ಸೂರ್ಯ ಸಮಪ್ರಭಾ ಅವಿಘ್ನಂ ಕುರು ಮೇ ದೇವ ಸರ್ವಕಾರ್ಯೇಷು ಸರ್ವದಾ. ಶಶಂಕಚಕ್ರಂ ಸಕಿರೀಟಕುಂಡಲಂ ಸಪೀತವಸ್ತ್ರಂ ಸರಸೀರುಹೇಕ್ಷಣಂ ಸಹಾರವಕ್ಷಸ್ಥಲ ಕೌಸ್ತುಭತ್ರಿಯಂ ನಮಾಮಿ ವಿಷ್ಣುಂ ಶಿರಸಾ ಚತುರ್ಭುಜಂ. ಗುರುಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣು ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರಃ ಗುರುಃ ಸಾಕ್ಷಾತ್ ಪರಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಗುರವೇ ಸರ್ವಲೋಕಾನಾಂ ಭಿಷಜೇ ಭವರೋಗಿಣಾಂ ನಿಧಯೇ ಸರ್ವವಿದ್ಯಾನಾಂ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ನಮಃ. हरि ओं सर्वेभ्यः शिक्षकदिनस्य शुभाशयः. वयं शेषाद्रिपुरं संयुक्तपदवीपूर्वविद्यालयस्य छात्राः स्मः. वयम् अत्र वेदिकायां मध्यमव्यायोगः इति नाटकं कुर्वन्तुम् आगताः स्मः. तत् नाटकस्य पात्रपरिचयम् एवमस्ति. वृद्धस्य पात्रं करोति विनयकुमारः, ब्राह्मण्याः पात्रं करोति कुमारी ऐश्वर्या, प्रथमस्य पात्रं करोति राकेश कुमारः, द्वितीयस्य पात्रं करोति कुमारी भुवना, तृतीयस्य पात्रं करोति प्रज्वल कुमारः, घटोत्कचस्य पात्रं करोति नवीन कुमारः, भीमसेनस्य पात्रं करोति कुमार बालाजी,
तथा हिडिम्बायाः पात्रं करोति कुमारी निधि। इदानीं सूत्रधाराः आगताः अस्ति, वयं पश्यामः। पायत्सवो सुरवधूहृदयावसादः पादो हरे कुवलयामलखङ्गनीला यः प्रोद्यस्त्रिभुवनक्रमणिरराज वैडूर्यसङ्क्रम इवाम्बरसागरस्य। एवं मार्यमिश्रान् विज्ञापयामि। अये किन्नु खलु मयि विज्ञापनशब्द इति श्रूयते? पश्यामि। भोस्ताता कोनु खलु एषः? भवतु विज्ञातम्। भो शब्दोच्चारणादस्य ब्राह्मणोऽयं न संशयः त्रास्यते निर्विशङ्केन केनचित् पापचेतसा। भोस्ताता कोनु खलु एषः? अन्त दृढम् एष खलु पाण्डवमध्यमात्मजो हिडिम्बाराणि सम्भूतो राक्षसाकृतवैरं ब्राह्मणजनः वित्रासयति। भो कष्टम् अत्र हि। भ्रान्तैः सुतैः परिवृतस्तरुणैः सादरैः वृद्धो द्विजो निशिचरानुचरस एषः व्याघ्रानुसारचकितो वृषभस्य धेनुः सन्त्रत्सवत्सक इवाकुलतामुपैति। जानामि सर्वत्र सदा च नाम द्विजोत्तमाः पूज्यतमाः पृथिव्याम् अकार्यमेवञ्च मयाद्य कार्यम् मातर्नियोगादपनीयशङ्काम्। ब्राह्मणी किं करिष्यामि मन्दभाग्य? ननु विक्रोशामः। माता कस्य वयं विक्रोशामः? ब्राह्मणी न वेतव्यं न वेतव्यं। मनस्विजना निवासयोग्यमिति श्रुत्वा विगत इव मे सन्त्रासा शङ्के नातिदूरेण पाण्डवाश्रमेण भवितव्यम्। गोस्ताता न तत्र पाण्डवः इति मन्ये। कथं त्वं जानीषे? श्रुतं मया। तस्मात् आगच्छत केनचित् ब्राह्मणेन शतकुम्भं नाम यज्ञम् अनुभवितो महर्षेः भौम्यास्य आश्रमं गताः इति। हताः स्मः। ताता न तु सर्व एव आश्रमपरिपालनार्थं स्थापितः किल मध्यमः। यद्येवं सन्निहिताः सर्वे पाण्डवाः स चापि अस्यां वेलायां व्यायामपरिचयनार्थं विप्रकृष्टदेशस्थ इति श्रूयते। निराशा स्मः। भवतु पुत्र यपशिश्रये तावदेनं अनन्तरं परिश्रमेण। पुत्र निर्वेदप्रत्यर्थिनी खलु प्रार्थना। भवतु पश्यामस्तावत्। भो पुरुष अस्त्यस्माकं मोक्षः। मोक्षोऽस्ति समयतः। कः समयः? अस्ति मे तत्र भवति जननी तथाहम् आज्ञप्तः। भो पुत्र मामोपवासने निसर्गार्थकमस्मिन् वनप्रदेशे कश्चन मनुष्यः प्रकृत्य नेतव्यः इति तथा मह्यं साधितो भवान्। वृद्धा राक्षसापसदः किमहं ब्राह्मणः श्रुतवान् वृद्धः पुत्रं शीलगुणान्वितं
पुरुषादस्य दत्वाहं कथं निर्वृत्तिमाप्नुयाम्। एष एव मे निश्चयः। यद्यर्थितो द्विजश्रेष्ठः पुत्रमेकं न संशयः सकुटुम्बः क्रनेनैव विनाशामुपयास्यसि। अहमनुगमिष्यामि भवन्तम्। वृद्धस्त्वमपसरा। ब्रवीमि खलु तावत् किञ्चित्। ब्रूहि शीघ्रम्। मम प्राणान् गुरुप्राणान् इच्छामि परिरक्षितुं रक्षणार्थं कुलस्यास्य मोक्तुमर्हसि मां भवान्। भवती न खलु श्रीजनोऽपि अभिमतस्तत्र भवत्या। ज्येष्ठमिष्टितं न शक्नोमि परित्यक्तुम्। ज्येष्ठपुत्रम् इच्छति तथा अहमपि कनिष्ठमिच्छामि। पित्रोरनिष्ठः कस्य दिनं प्रियः? अहं प्रीतोऽस्मि, शीघ्रमागच्छ। धन्योऽस्मि यद्गुरुप्राणाः स्वप्राणैः परिरक्षिताः बन्धुस्नेहाद्भिमहतः कायस्नेहस्तु दुर्लभः। अभिवादे। अनुग्रहीतोऽस्मि अम्ब। अभिवादे। जाता चिरञ्जीव। भोः पुरुष किञ्चित् अब्रवीमि। ब्रूहि शीघ्रम्। एतस्मिन् वनान्तरे जलाशयः वर्तते। तत्रमेव प्रकल्पित परलोकस्य पिपासप्रतीकारं करिष्यामि। दुरव्यवसायिन् गम्यताम्। अतिक्रामति मातुराहारः कालः। शीघ्रमागच्छ। परिमुषिताः स्मः। भोः परिमुषिताः स्मः। चिरायते खलु ब्राह्मणवटुः। अतिक्रामति मातुराहारः कालः। किं न खलु करिष्ये। भवतु दृष्टं। भो ब्राह्मण आह्वयतां तव पुत्रः। अतिराक्षसं खलु ते वचनं। कथं रक्ष्यते। मर्शयतु भवान् मर्शयतु। अयं मे प्रकृतिदोषः। अतः किं नाम तव पुत्रः? तपस्वी मध्यमः। मध्यम इति सादृशमस्य अहमेव आह्वयामि। भो मध्यम मध्यम शीघ्रमागच्छ। कस्यायां स्वरः? चिरायते खलु ब्राह्मणवटुः। उच्चैः शब्दापयामि। भो मध्यम मध्यम शीघ्रमागच्छ। भोः को नु खलु एतस्मिन् मम वनान्तरे व्यायामविघ्नमुत्पाद्य मध्यमामिति शब्दापयति। भवतु पश्यामस्तावत्। अहो दर्शनीयोऽयं पुरुषः। चिरायते खलु ब्राह्मणवटुः। उच्चैः शब्दापयामि। भो मध्यम मध्यम शीघ्रमागच्छ। भोः प्राप्तोऽस्मि। न खल्वयं ब्राह्मणवटुः। अहो दर्शनीयोऽयं पुरुषः। अतः खलु अहं प्राप्तः। किं भवानपि मध्यमः? न तावत् परः। मध्यमोऽहमवद्यानाम् उत्सुकानां च मध्यमः
मध्यमोऽहं क्षितौ भद्रा भ्रातॄणामपि मध्यमः मध्यमः पञ्चभूतानां पार्थिवानां च मध्यमः भवेत् च मध्यमो लोके सर्वकार्येषु मध्यमः। भवान् इदानीं कल्पसि मध्यमः मध्यमः इतः ओ मध्यम परित्रायस्व ब्राह्मणकुलम् न भेतव्यं मध्यमोऽहम् अभिवादये अनुग्रहीतोऽस्मि कुतो भयमार्यस्य श्रूयताम् अहं खलु कुरुराजेन युधिष्ठिरेण अधिष्ठितपूर्वे कुरुजाङ्गले यूपग्रामवास्तव्यो माटरसगोत्रश्च केशवदासो नाम अहं ब्राह्मणः तस्य ममोत्तरस्यां दिशि उद्यामकग्रामवासी कल्पशाखाद्वर्युः अहं यज्ञबन्धुर्नाम अस्ति तस्य पुत्रोपनयनार्थं सकलत्रोऽस्ति प्रस्थितः अरिष्टोस्तु पन्थाः ततस्ततः ततो मामेषाहिह सजलजलदगात्रपद्मपात्रयताक्षो मृगपतिगतिलीलो राक्षसः प्रोग्रदंष्ट्रः जगति विगतशङ्कस्त्वद्विधानं समक्षं सश्रुतपरिजनं भो हन्तु कामो विपैति। एवम् अनेन ब्राह्मणजनस्य मार्गविघ्नः कृतः भवतु निग्रहीष्यामः तावदेनं। भो पुरुष तिष्ठ एष स्थितोऽस्मि। किमर्थं ब्राह्मणजनम् अपराध्यसि? अथ किं राहुरेव निवृत्तः व्यवहारोऽयं सदारस्वनयैः सह सर्वापराधे अवध्यत्वान् मुच्यतां द्विजसत्तमः। नामृच्यते भो पुरुष मुच्यतां नामृच्यते मुच्यतामिति विस्त्रब्धं ब्रवीति यदि मे पिता न मुच्यते तथा हेषो गृहीतो मातुराज्ञयात्। कथं मातुराज्ञेति अहो गुरुशुश्रेषु खल्वयं तपस्वी। भो पुरुष प्रष्टव्यं खलु दावदपरः। ब्रूहि शीघ्रं। भो पुरुष किं नाम ते माता? श्रूयतां हिडिम्बा नाम राक्षसी। एवं हिडिम्बायाः पुत्रोऽयं सदृशो ह्यस्य गर्वः। भो पुरुष मुच्यतां नामुच्यते। भो ब्राह्मण गृह्यतां तव पुत्रः अयमेव अनुगमिष्यामः। मामा भवानेवम्। आर्य मामैवम् अहं क्षत्रियकुलोत्पन्नोऽहम्। एषः क्षत्रियोऽयं तेनस्य दर्पः भवतु इमेव गृहीत्वा नेष्यामि। अतः केनायं वारितः? केनायं वारितः? मया। किं त्वया? अतः किं? भवान् वा गच्छतु। अत एव शक्तिरस्ति बलात्कारेण मां नय। किं मां प्रत्याभिचारितो भवान्? मया पुत्रेण जानीते। कथं तव पुत्रोऽहम्। मर्शयतु भवान् मर्शयतु। सर्वेषु प्रजाः क्षत्रियपुत्रोऽहम् इति मा जानीते। भवितव्यम्।
शपामि सत्येन भयं न जाने ज्ञातुं तदिच्छामि भवत्समीपे किं रूपमेतत् वद भद्रतस्य गुणागुणज्ञाः सदृशं प्रपद्ये एषते भयमुपादिशामि गृह्यतां तव आयुधम् आयुधमिति गृह्यताम् कथमिव काञ्चनस्तम्भसदृशो रिपूणां निग्रहे रथः अयं तु दक्षिणो बाहुरायुधं सहजं मम इममेव पित्रोऽहं भीमसेनस्य आगच्छतु अवहितोऽस्मि कथमनेनापि न शक्यते हन्तुम् अतः किं नु खलु करिष्ये भवतु दृष्टम् अस्ति मातृप्रसादलब्धो मायापाशः तेन बन्धेन नेष्यामि भोगिरे आपस्तावतु अत्रस्तावतु भो ब्राह्मण महेश्वर प्रसादो लब्धो मायापाश मोक्ष मंत्रः जपामि गो ब्राह्मण कुमारः आनय कमण्डलः कथमनेनापि न शक्यते हन्तुम् भवतु दृष्टम् भो ब्राह्मण पूर्वस्य समयं स्मर पूर्वस्य समयं किम् आनः त्वया गच्छ आगच्छतु इह तिष्ठ त्वदागमन मुम्बया निवेदयामि अम्बा जाता चिरञ्जीवा भवत्याः आनीतो मानुषः जाता कीदृशः मनुष्यः आनीतः भवति रूपमात्रेण मानुषः न वीर्येण किं ब्राह्मणः न ब्राह्मणः अथवा स्थवीरः न स्थवीरः किं बालः न बालः यद्देव पश्यामि तावदेनम् किमेष मनुष्यः आनीतः अम्बा कोऽयम् उन्मत्त
उन्मत्तक दैवतं खलु अस्माकं कस्य दैवतं तव च मम च का प्रत्ययः अयं प्रत्ययः जयतु आर्यपुत्र अये देवी हिडिम्ब अस्माकं भ्राष्टराजानां भ्रमता गहने वने जातकारुण्यया देवी संतापो नाशितस्त्वया। हिडिम्ब किं त्वम् आर्यपुत्र ईदृशमिव उन्मत्तक अभिवादय पितरं भोस्ताता अहं साधातराशमरधवाग्निघटोद्गचोऽहम् अभिवादये पुत्रक्षापालं क्षन्तुम् अर्हसि। हे हे पुत्र अहं तार्तराष्ट्रवनदवाग्निः पुत्रापेक्षिणी पितृहृदयानि पुत्र अतिबलपराक्रमो भव अनुग्रहीतोऽस्मि। पुत्रः किं कुर्मः? एवं भीमसेनपुत्रोऽयं घटोत्कचः। पुत्र घटोत्कच अभिवादये। भगवान् अभिवादये। पितृसदृशा गुरुकीर्तिर्भव। अनुग्रहीतोऽस्मि। भो वृकोदर रक्षितम् अस्मत्कुलं स्वकुलम् उद्धृतं च तस्मात् गच्छामस्तावत्। हिडिम्बे इतस्तावत् वत्स घटोत्कच इतस्तावत् उत्तमातिथ्यमनेन जीवितप्रदानेन तस्मात् गच्छामस्तावत्। यथा नदीनां प्रभवः समुद्रो यथा हुनीनां प्रभवो हुनाशनः यथेन्द्रियाणां प्रभवं मनोः